ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಇವತ್ತು ಒಂದು ಅಪರೂಪದ ದ್ವಾದಶಿ ಇಂತಹ ದ್ವಾದಶಿ ಮುಂದೆ ಎಂದಿಗೂ ಬರುವುದಿಲ್ಲ ಏಕೆಂದರೆ ಇವತ್ತು ದ್ವಾದಶಿಯಂದು ಶುಕ್ಲಯೋಗ ಮತ್ತು ಬ್ರಹ್ಮಯೋಗಗಳ ಸಮಾಗಮವಾಗಿದೆ ಈ ದಿನ ಈ ಶಕ್ತಿಶಾಲಿ ಗುರು ರಾಘವೇಂದ್ರರ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸಕಲ ಬಾಧೆ ಸಂಕಷ್ಟಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಹಿಂದಿನ ಎಲ್ಲ ಜನ್ಮಗಳ ಶಾಪದಿಂದ ಮುಕ್ತಿ ದೊರೆಯುತ್ತದೆ ಗ್ರಹಬಾಧೆ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ದಯಾಭಾವ ನಮ್ಮಲ್ಲಿ ಹೆಚ್ಚಾಗುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಮೊದಲು ನಾವು ಗುರುರಾಯರ ಪವಾಡದ ಒಂದು ಸತ್ಯ ಘಟನೆಯನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ ಒಂದು ಊರಿನಲ್ಲಿ ಒಬ್ಬರು ದಂಪತಿ ಇದ್ದರು ಅವರಿಗೆ ಮದುವೆಯಾಗಿ ಹಲವಾರು ವರ್ಷಗಳಾದರೂ ಅವರಿಗೆ ಸಂತಾನ ಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗಿರಲಿಲ್ಲ ಅವರು ಗುರುರಾಯರ ವ್ರತ ಮಾಡಲಿಕ್ಕೆ ಶುರು ಮಾಡಿದ್ರು ಮತ್ತು ಚಿಕಿತ್ಸೆಯನ್ನು ಕೂಡ ತೆಗೆದುಕೊಳ್ಳುತ್ತಿದ್ದರು ಸಂತಾನಕ್ಕೋಸ್ಕರ ಅವರು ಪಡೆದುಕೊಳ್ಳುತ್ತಿದ್ದ ಚಿಕಿತ್ಸೆ ಫಲಕಾರಿಯಾಗಲಿಲ್ಲ ಈಗಿರುವಾಗ ಆ ದಂಪತಿಗೆ ಒಂದು ಕನಸು ಬಿದ್ದಿತು ಆ ಕನಸಿನಲ್ಲಿ ಅವರು ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಯ ಪ್ರಸಿದ್ಧ ದೇವಾಲಯವಾದ ಮಂತ್ರಾಲಯದಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತೆಗೆದುಕೊಳ್ಳುತ್ತಿದ್ದರು ಆಗ ಮಂತ್ರಾಕ್ಷತೆ ಕೊಡುತ್ತಿದ್ದ ಸ್ವಾಮಿಗಳು ಅವರಿಗೆ ಚಿಂತಿಸಬೇಡಿ ನಿಮಗೆ ಗಂಡು ಮಗುವಿನ ಜನನವಾಗುತ್ತದೆ ಎಂದು ಹೇಳಿದರು ಕನಸಿನಲ್ಲಿ ಸ್ವಾಮಿಗಳು ಹೇಳಿದ ರೀತಿಯೇ ಆ ದಂಪತಿಗೆ ಒಂದು ವರ್ಷದ ನಂತರ ಗಂಡು ಮಗುವಿನ ಜನನವಾಯಿತು ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ದೇವಶಯನಿ ಏಕಾದಶಿ ತಿಥಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ಪದ್ಮನಾಭಾತಿಥಿ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ರಂಜಿತಾ ಶರ್ನಿಲ್ ರಂಜಿತಾ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ನೂರ ಎಂಟು ಬಾರಿ ಪ್ರತಿದಿನ ಕೇಳಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ ಗುರುರಾಯರ ತಂದೆಯ ಹೆಸರೇನು ಎ ರಾಮಭಟ್ಟ ಬಿ ಕನಕಾಚಲ ಭಟ್ಟ ಸಿ ಕೃಷ್ಣ ಭಟ್ಟ ಡಿ ತಿಮ್ಮಣ್ಣ ಭಟ್ಟ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ದ್ವಾದಶ ವಿಶೇಷ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಗುರುವೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ದಯಾ ದಾಕ್ಷಿಣ್ಯವೈರಾಗ್ಯವಾಕ್ಪಟವ ಮುಖಾಂಕಿತ ರಾಘವೇಂದ್ರ ನ ವಿದ್ಯತೆ ಓಂ ಶ್ರೀ ಗುರುವೇ ನಮಃ दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः वाँ वा शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न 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 विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न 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 विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न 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 विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न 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 विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न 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 विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान विद्यते ॐ श्रीगुरुवे नमः दया दाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः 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 शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोन्यो राघवेन्द्रा न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः वा शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दयादाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः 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 शापानुग्रहशक्तोन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः दया दाक्षिण्यवैराग्यवाक्पटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते ॐ श्रीगुरुवे नमः